ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात कार्यक्रमे भवतां स्वागतम्। अद्यतनं नवम्बर मासिकं 26 दिनं वयं कथमपि विस्मर्तुं न शक्नुमः। अद्यतने एव दिवसे देशे सर्वतः जघन्यम् आतङ्क्याक्रमणं जातमासीत्। आतङ्किभिः मुम्बई महानगरं देशश्च कम्पितः कृतः। परम् एतत् भारतस्य सामर्थ्यमस्ति यद्वयं तस्मात् आक्रमणात् अपगताः अथ पूर्णोत्साहेन आतङ्कवादं दमयन्तः अपि स्मः। मुम्बई आक्रमणे स्वजीवनम् अर्पितवद्भ्यः सर्वजनेभ्यः अहं श्रद्धाञ्जलिं समर्पयामि। एतस्मिन् आक्रमणे ये खलु अस्माकं वीराः वीरगतिं प्राप्नुवन् देशः अद्य तान् स्मरति। मम परिवारजनाः नवम्बर मासिकं 26तमम् अद्यतनं दिनम् इतोपि अत्यन्तं महत्त्वपूर्णमस्ति। 49-1990 वर्षे अद्यतने एव दिने संविधानसभया भारतस्य संविधानम् अङ्गीकृतम्। अहं स्मरामि 15-2000 वर्षे यदा वयं बाबा साहब अम्बेडकर वर्यस्य सपादैकशततमीं जन्मजयन्तीम् आचरन्तः आस्म, तदा एव एषः विचारः आगतः यत् नवम्बर मासस्य 26 दिनं संविधानदिवसतेन आचरेम। ततः आरभ्य च प्रतिवर्षम् अद्यतनम् एतद्दिनं वयं संविधानदिवसरूपेण आचरन्तः स्मः। अहं सर्वान् देशवासिनः प्रति संविधानदिवसस्य शुभकामनाः प्रकटयामि। वयं च मिलित्वा नागरिककर्तव्यानि प्राथमिकतापूर्वकं निभालयन्तः विकसित भारतस्य संकल्पम् अवश्यं पूर्णं करिष्यामः। सखायः, वयं सर्वेपि जानीमः यत् संविधानस्य निर्माणे वर्षद्वयं 11 मासाः अथ 18 दिनानि इत्येतावान् समयः अवाप्तः आसीत्। श्री सच्चिदानन्द सिन्हावर्यः संविधानसभायाः सर्वतः वयोवृद्धः सदस्यः आसीत्। 6 देशानां संविधानानाम् अध्ययनात् अथ दीर्घकालिकचर्चायाः अनन्तरम् अस्माकं संविधानस्य प्रारूपं निर्मितम्। प्रारूपनिर्मितेः अनन्तरम् अन्तिमरूपप्रदानात् पूर्वं तस्मिन् 2000 संशोधनानि कृतानि आसन्। 50-उत्तर-ऊनविंशशततमे वर्षे संविधानप्रवर्तनानन्तरमपि अधुना यावत् 6+100 संविधाने संशोधनं कृतम्। समयं, परिस्थितिं, देशस्य आवश्यकताश्च अभिज्ञाय विभिन्नैः प्रशासनैः विभिन्नकाले संशोधनानि कृतानि। परम् एतदपि दुर्भाग्यम् एव यत् संविधानस्य प्रथमं संशोधनं फ्रीडम ऑफ स्पीच इति कथनस्वातन्त्र्यस्य अथ फ्रीडम ऑफ एक्सप्रेशन इति अभिव्यक्तिस्वातन्त्र्यस्य च अधिकारेषु न्यूनीकरणाय कृतमासीत्। तत्रैव संविधानस्य 44तम संशोधनमाध्यमेन आपत्कालसमये विहितानां दोषाणां परिष्कारः कृतः आसीत्। सखायः, एतदपि अत्यन्तं प्रेरकमस्ति यत् संविधानसभायाः कतिपयसदस्याः मनोनीताः आसन्, यस्यां 15 महिलाः अवर्तन्त। एवं हि एका सदस्या हंसा मेहता वर्या आसीत्, यया महिलाधिकाराय न्यायाचरणाय च कार्याचरितम् आसीत्। तदा भारतं तेषु देशेषु आसीत् यत्र महिलाभ्यः संविधानानुसारं मताधिकारः आसीत्। राष्ट्रनिर्माणे यदा सर्वेषां सहयोगः भवति तदा एव सर्वदृष्ट्यविकासः भवति। मम सन्तोषः अस्ति यत् संविधाननिर्मातॄणां तां दूरदृष्टिं पालयन्त्या अधुना भारतीय संसत्सभया नारीशक्तिवन्दनाधिनियमः अभ्युपगतः। नारीशक्तिवन्दनाधिनियमविधेयकम् अस्माकं लोकतन्त्राय संकल्पशक्तेः उदाहरणरूपम् अस्ति। एतत् हि विकसित भारतस्य अस्माकं संकल्पाय गतिप्रदानाय अत्यन्तं सहायकं भविष्यति। मम परिवारजनाः, राष्ट्रनिर्माणस्य नेतृत्वं यदा जनार्दनरूपा जनता सम्भालयति तदा विश्वस्य कापि शक्ति तं देशं विकासपथाच्युतं कर्तुं न शक्नोति। अद्य भारते अपि स्पष्टतया दृश्यमानम् अस्ति यत् अनेकेषां परिवर्तनानां नेतृत्वं देशस्य 40-उत्तर-100 जनता कुर्वती अस्ति। एतस्य प्रत्यक्षम् उदाहरणं वयं पर्वकाले दृष्टवन्तः। गतमासे मन की बात कार्यक्रमे अहं वोकल फॉर लोकल इति अर्थात् स्थानीयोत्पादान् क्रेतुं सबलम् उक्तवान् आसम्।
विगतेषु कतिपयदिनेषु एव दीपावली, भ्रातृद्वितीया अथ च सूर्यषष्ठी इत्येतेषु पर्वसु देशे 4,00,00,000 धनराशेः व्यापारः अभवत्। एतस्मिन् च अवधौ भारतनिर्मितान् उत्पादान् क्रेतुं जनेषु महान् उत्साहः दृष्टिङ्गतः। अधुना तु गृहस्य बालाः अपि आपणेषु वस्तुक्रयसमये एतत् पश्यन्ति यत् तस्मिन् वस्तुनि भारतनिर्मितं लिखितम् अस्ति उत न। न एतावदेव, अध्यन्तरजालं वस्तुक्रयसमये जनाः अधुना वस्तुनः उत्पत्तिस्थलदर्शनं नैव विस्मरन्ति। सखायः यथा स्वच्छ भारताभियानस्य सफलता एव तस्य अभियानस्य प्रेरणा संवृत्ता, तथैव वोकल फॉर लोकल इति स्थानीय निर्मितिक्रयस्य सफलता विकसित भारतस्य किं च समृद्ध भारतस्य विकासद्वाराणि उद्घाटयति। स्थानीय निर्मितिक्रयस्य एतद् अभियानं पूर्णदेशस्य अर्थव्यवस्थां दृढां करोति। स्थानीय निर्मितिक्रयस्य अभियानं वृत्तेः प्रतिभूतिः अस्ति, विकासस्य च प्रतिभूतिः अस्ति। वस्तुतः एतद्देशस्य सन्तुलित विकासस्य प्रतिभूतिः अस्ति। अनेन नगरवासिभ्यः ग्रामवासिभ्यश्च समानावसराः उपजायन्ते। एतेन स्थानीय उत्पादेषु मूल्यसंस्करणमार्गः अपि निर्मितः भवति। अथ कदाचित् वैश्विकार्थव्यवस्थायाम् उच्चावचः भवति, तदा स्थानीय निर्मितिक्रयस्य आस्माकिनः मन्त्रः आस्माकीनाम् अर्थव्यवस्थामपि संरक्षितां करोति। सखायः भारतीयोत्पादं प्रति एतादृशी भावना केवलम् उत्सवं यावत् परिसीमिता न स्यात्। सम्प्रति विवाहकालः अपि आरब्धः वर्तते। केषाञ्चित् व्यापारसङ्घटनानां पूर्वानुमानं वर्तते यद् अस्मिन् विवाहकालसन्दर्भे प्रायः 5,00,000,000,000 व्यवसायः भवितुं शक्नोति। विवाहसम्बद्धक्रयणावसरे अपि भवन्तः सर्वे भारते विनिर्मितेभ्यः उत्पादेभ्यः एव महत्त्वं कल्पयन्तु। अन्यच्च यदा विवाहसम्बद्धा चर्चा आरब्धा वर्तते तदा एकः विषयः माम् आबहुकालात् पीडयति। किञ्च मम मनसः पीडाम् अहं मदीयकुटुम्बजनेभ्यः न वदिष्यामि चेत् कस्मै वा वदिष्यामि। भवन्तः चिन्तयन्तु, किञ्चन नूतनमेव प्रचलनं निर्मीयमानं वर्तते यत् एतेषु दिनेषु कानिचन कुटुम्बानि विदेशं गत्वा विवाहाचरणं कुर्वन्ति। किम् एतत् अनिवार्यम् अस्ति? भारतीय मृदायां भारतीयजनानां मध्ये च यदि विवाहम् आचरेम तर्हि देशस्य धनं देशे एव स्थास्यति। देशस्य जनैः भवतः विवाहप्रसङ्गे कश्चन सेवावसरः प्राप्येत। निर्धना जना अपि स्वीयबालेभ्यः भवतः विवाहविषये वदिष्यन्ति। किं भवन्तः स्थानीयनिर्मितिक्रयः, स्थानीयमुखरत्वं, वोकल फॉर लोकल इत्येतत् नामकम् अभियानमिदं विस्तारयितुं शक्नुवन्ति? किमर्थं न वयं विवाहसदृशं कार्यक्रमं स्वस्मिन् देशे एव कुर्याम? यथा भवद्भ्यः व्यवस्था अपेक्षिता तादृशी व्यवस्था साम्प्रतम् अत्र न स्यात्, परन्तु यदि वयम् एतादृशानि आयोजनानि कुर्याम तर्हि व्यवस्था अपि विकसिताः स्युः। अयं विषयः अत्यन्तं सम्पन्नैः कुटुम्बैः सह सम्बद्धः वर्तते। अहम् आशासे यत् मदीया इयं पीडा तादृशान् सम्पन्नान् कुटुम्बान् यावत् अवश्यं प्राप्स्यति। मदीयाः कुटुम्बजनाः उत्सवानाम् अस्मिन् काले इतोपि महदेकं प्रचलनं द्रष्टुं लब्धम्। एतत् अनवरतया द्वितीयं वर्षं वर्तते यद् दीपावल्याः अवसरे रोकधनप्रदानपुरस्सरं वस्तुक्रयणस्य प्रचलनं शनैः शनैः न्यूनं जायमानं वर्तते। तन्नाम साम्प्रतं जनाः अधिकाधिकं डिजिटल पेमेंट इति अध्यन्तर्जालीयं धनव्ययं कुर्वन्ति। एतदपि उत्साहदायकं वर्तते। भवन्तः इतोपि कार्यमेकं कर्तुं शक्नुवन्ति। भवन्तः निश्चिन्वन्तु यत् एकमासं यावत् भवन्तः UPI माध्यमेन उत केनापि अन्येन डिजिटल इति अङ्कीय माध्यमेन एव व्ययं करिष्यन्ति, रोकधनप्रदानेन नैव व्यवहरिष्यन्ति। भारते डिजिटल क्रान्तेः साफल्यम् एतत् कार्यम् अत्यन्तं सुलभम् अकरोत्। किञ्च यदा एकमासः अतीतः स्यात् तदा भवन्तः स्वीयम् अनुभवं, स्वीयं भावचित्रं च मया संविभाजयन्तु। अहम् इदानीम् आरभ्य भवद्भ्यः अग्रिमाः स्वीयाः शुभकामनाः प्रयच्छामि। मदीयाः कुटुम्बजनाः अस्माकं युवसखायः देशाय इतोपि एकाम् आनन्दवार्तां प्रदत्तवन्तः सन्ति, या च अस्मभ्यं गौरवप्रदायिका वर्तते। बुद्धिमत्ता, विचाराः, नवाचारश्च अद्यत्वे भारतीययूनाम् अभिज्ञानं वर्तते।
अत्र प्रविधि समन्वयेन तेषां बौद्धिक सम्पदः निरन्तरं वर्धन्ते। देशस्य सामर्थ्य विवर्धिकाः इमाः सम्पदः कस्याश्चित् महत्त्वपूर्णायाः प्रगतेः द्योतकं विद्यते। अयं विषयः भवद्भ्यः रोचेत यत् 2020 वर्षे भारतीयानां पेटेंट इति स्वाम्यावेदनेषु प्रतिशतम् 31 यावत् संवृद्धि संजाता। विश्व बौद्धिक संपत् संघटनम् अत्यन्तं रोचकं प्रतिवेदनं प्रास्तौत्। प्रतिवेदनमिदं संसूचयति यत् स्वाम्य संचिका कर्तृषु सर्वेषाम् अपेक्षया अग्रेसरेषु प्राथम्येन विद्यमानेषु 10 टॉप 10 इति देशेषु अपि एतादृशं पूर्वं कदापि न संजातम्। एतादृशीभ्यः महतीभ्यः उपलब्धिभ्यः अहं युव मित्रेभ्यः अनेकाः शुभकामनाः प्रयच्छामि। अहं स्वीयेभ्यः युवमित्रेभ्यः एनं विश्वासं प्रयच्छामि यत् अयं देशः प्रतिपदं भवद्भिः सह वर्तते। शासनेन यः प्राशासनिकः वैधानिकः च परिष्कारः अक्रियत तदनन्तरम् अद्य अस्माकं युवानः नवप्रवर्तनकार्ये संलग्नाः सन्ति। 10 वर्ष पूर्वतनाभिः दत्तसामग्रीभिः आधारसामग्रीभिः वा तोलयामः चेत् अद्य अस्माकं स्वाम्यम् इत्यस्मै 10 गुणितम् अधिकं मान्यत्वम् उपलब्धं वर्तते। वयं सर्वे जानीमः यत् स्वाम्येन न केवलं देशस्य बौद्धिक सम्पदः वर्धन्ते अपितु अनेन विनूतनाः अवसराः समुपलभ्यन्ते। न केवलम् एतावदेव अपितु एताः नूतनोद्यमानां शक्तिं क्षमतां चापि वर्धयन्ति। अद्यत्वे अस्माकं विद्यालयेषु बालेषु अपि नवाचार भावना संवर्धमाना वर्तते। अटल टिंगरिंग लैब, अटल इनोवेशन मिशन इत्यत्र महाविद्यालयेषु उद्भवन केन्द्रेषु नवोद्यम भारतस्य अभियानस्य सतत प्रयत्नानां परिणामाः देशवासिनां पुरतः सन्ति। अयं सूचकाङ्कः अपि भारतस्य युवशक्तेः नवाचारशक्तेश्च प्रत्यक्षम् उदाहरणं वर्तते। अनेनैव उत्साहेन अग्रेसरन्तः वयं विकसितभारतस्य सङ्कल्पम् अपि सम्प्राप्य प्रदर्शयिष्यामः। अत एव अहं पौनः पुण्येन कथयामि, जय जवान, जय किसान, जय विज्ञान, जय अनुसंधान इति। मम प्रियाः देशवासिनः, भवन्तः स्मरेयुः यत् केभ्यश्चित् दिनेभ्यः पूर्वं मन की बात इत्यत्र अहं भारते महत्या संख्यया सञ्जायमानानां मेलकानां विषये चर्चितवान् आसम्। तदानीम् एतादृश्याः स्पर्धायाः अपि विचारः कृतः आसीत् यत्र जनाः मेलासम्बद्धानि चित्राणि इतरत्र सहकुर्युः। संस्कृतिमन्त्रालयः एतदधिकृत्य मेलाकालीन सामग्र्यः इत्यस्य आयोजनं कृतवान् आसीत्। एतत् विज्ञाय भवद्भ्यः रोचेत यद् अस्मिन् सहस्रं जनाः सहभागं कृतवन्तः, किञ्च बहवः जनाः पुरस्कारमपि लब्धवन्तः। कोलकाता वास्तव्यः राजेशधरवर्यः चरकमेलायां फूद्गक्रीडनक विक्रेतॄणाम् अद्भुतभावचित्रेभ्यः पुरस्कारं प्राप्तवान्। एताः मेलाः ग्रामीणबङ्गक्षेत्रे अत्यन्तं लोकप्रियाः वर्तन्ते। वाराणस्या होली पर्व प्रदर्शनं कर्तुम् अनुपमसिंहवर्याय मेलाचित्रपुरस्कारः सम्प्राप्तः। अरुण कुमार नलीमेलावर्यः कुलसाई दशहरा इत्यनेन सम्बद्धम् आकर्षकपक्षप्रदर्शनाय पुरस्कृतः। तथैव पण्ढरपुरस्य भक्तिप्रदर्शनात्मकं भावचित्रं सर्वाधिक रोचकभावचित्रे परिगणितं, यच्च महाराष्ट्रस्य एव एकः सज्जनः श्रीमान् राहुलवर्यः प्रेषितवान् आसीत्। अस्यां स्पर्धायां बहूनि भावचित्राणि मेला सन्दर्भे समुपलब्धानां स्थानीय व्यञ्जनानाम् अपि आसीत्। अस्मिन् सन्दर्भे पुरुलिया वास्तव्यस्य आलोक अविनाशवर्यस्य भावचित्रं पुरस्कारं प्राप्नोत्। सः एकस्मिन् मेलक सन्दर्भे बंग ग्रामीण क्षेत्रस्य अशन परम्परां प्रदर्शितवान् आसीत्। प्रणब बसाकवर्यस्य तद् भावचित्रमपि पुरस्कृतं सञ्जातं, यत्र भगोरिया महोत्सव सन्दर्भे महिलाः कुल्फी खाद्यस्य आनन्दम् अनुभवन्ति स्म। रूमेलावर्या छत्तीसगढ़स्य जगदलपुरस्य एकस्मिन् ग्रामे मेलायां भर्जिकाम् आस्वादयन्तीनां महिलानां भावचित्राणि प्रेषितवती आसीत्। एतानि अपि पुरस्कृतानि। सखायः मन की बात इत्यनेन माध्यमेन अद्य प्रत्येकं ग्रामेषु, विद्यालयेषु, पञ्चायत इत्येतेषु अयम् आग्रहः वर्तते यत् ते निरन्तरम् एतादृशीनां स्पर्धानाम् आयोजनं कुर्युः।
अद्यत्वे तु सामाजिक संचार माध्यमानाम् एतादृशी शक्ति विद्यते, प्रविधिः जंगम दूरभाषा च प्रतिगृहं सम्प्राप्ताः सन्ति। भवतां स्थानीय पर्व भवतु उत उत्पादाः, भवन्तः एतादृशमाध्यमैः तत्सर्वं वैश्विकं कर्तुं शक्नुवन्ति। सखायाः प्रतिग्रामं प्रवर्तमानानां मेलानाम् इव अत्र अस्माकं विभिन्नानां नृत्यानामपि स्वीया काचित् महती परम्परा विद्यते। झारखंड, ओडिशा, बंगाल इत्येतेषां जनजातीय प्रदेशेषु एकम् अत्यन्तं प्रसिद्धं नृत्यं वर्तते यत् छऊ नाम्ना अभिज्ञायते। नवंबर मासस्य 15 दिनाङ्कात् आरभ्य 17 दिनाङ्कं यावत् एकं भारतं श्रेष्ठं भारतम् इति भावनया सह श्रीनगरे छऊ पर्वणः आयोजनं कृतम्। अस्मिन् कार्यक्रमे सर्वे छऊ नृत्यस्य आनन्दम् अनुभूतवन्तः। श्रीनगरस्य नवयुवकेभ्यः छऊ नृत्यस्य प्रशिक्षणाय एकस्याः कार्यशालायाः अपि आयोजनम् अभवत्। अनेनैव प्रकारेण कतिपयेभ्यः सप्ताहेभ्यः पूर्वं कठुआ जनपदे बसोहली उत्सवः आयोजितः। एतत् स्थलं जम्मूतः सार्धैकशत किलोमीटर मितं दूरं वर्तते। अस्मिन् उत्सवे स्थानीयकलानां, लोकनृत्यानां, पारम्परिक रामलीला प्रदर्शनपरम् आयोजनम् अत्र अभवत्। सखायाः भारतीय संस्कृतेः सौन्दर्यं सऊदी अरब इत्यत्रापि अनुभूतः। अस्मिन्नेव मासे सऊदी अरब इत्यत्र संस्कृतोत्सवः नाम्ना एकम् आयोजनं सञ्जातम्। अयं संस्कृतोत्सवः स्वीया शैल्या अनुपमः आसीत्, यतः एषः सम्पूर्णः कार्यक्रमः एव संस्कृतमयं, संस्कृतेन वा आसीत्। तत्र संवादाः, संगीतं, नृत्यं सर्वं संस्कृतेन एव प्रस्तुतम्। अस्मिंश्च तत्रत्यानां स्थानीयजनानां सहभागितापि समवलोकिता। मम परिवारजनाः स्वच्छ भारतं कार्यक्रमः इदानीं सम्पूर्णदेशस्य प्रियविषयः सञ्जातः। एषः मम तु प्रियविषयः अस्त्यैव। तथा च यदेवाहम् एतत् सम्बद्धां कामपि वार्तां प्राप्नोमि, मम मनः अत्र गच्छत्येव। स्वभावतया च तद्विषयः मन की बात इत्यत्र स्थानं प्राप्नोत्येव। स्वच्छ भारताभियानेन शुद्धतायाः, जनस्वच्छतायाश्च विषये जनानां दृष्टिः परिवर्तिता अस्ति। एषः उपक्रमः सम्प्रति राष्ट्रिय भावनायाः प्रतीकः सञ्जातः, येन कोटिशो देशवासिनां जीवनं श्रेष्ठतरं विहितमस्ति। एतेनाभियानेन विभिन्नवर्गाः, विशेषतश्च युवानः सामूहिक सहभागितायै उत्प्रेरिताः सन्ति। एतादृशः एव एकः प्रशंसनीयः प्रयासः सूरतनगरे दृष्टः। यूनाम् एकेन दलेन अत्र प्रोजेक्ट् सूरत् इत्येतत् आरब्धमस्ति। अस्य लक्ष्यं सूरतनगरम् आदर्शरूपेण स्थापनीयमस्ति, यद्धि स्वच्छतायाः, स्थायी विकासस्य च उत्तमम् उदाहरणं भवतु। सफाई संडे इति नाम्ना आरब्धेऽस्मिन् प्रयासे सूरतस्य युवानः प्रथमं सार्वजनिकस्थानानां, डुमास समुद्रतटस्य च स्वच्छतां कुर्वन्ति स्म। अनन्तरम् एते जनाः तापीनद्याः तटीयक्षेत्राणामपि स्वच्छतायां सर्वात्मना प्रवृत्ताः सञ्जाताः। भवन्तश्च एतत् ज्ञात्वा प्रसन्नाः भविष्यन्ति यत् सत्वरमेव एतत् सम्बद्धानां जनानां संख्या 50,000 सञ्जाता। जनेभ्यः अवाप्तेन समर्थनेन दलस्य आत्मविश्वासः वर्धितः। तदनन्तरं च तैः अवकराणां सङ्ग्रहणकार्यमपि आरब्धम्। भवन्तः विस्मिताः भविष्यन्ति यद् एतेन दलेन लक्षशः किलोमितः अवकरः अपसारितः। आधारभूतस्तरे सम्पादिताः एतादृशाः प्रयासाः महत् परिवर्तनकारिणः भवन्ति। सखायाः गुजराततः एव अन्यापि सूचना अवाप्ता अस्ति। कतिपय सप्ताह पूर्वं तत्र अम्बाजीनगरे भादर्वी पूनम मेलकस्य आयोजनं विहितमासीत्। अस्मिन् मेलके 50 लक्षाधिकाः जनाः आगताः। एतन्मेलकं प्रतिवर्षं भवति। अस्य विशेषतमं वृत्तमासीत् यदत्र समागतैः जनैः गब्बर पर्वतस्य महदंशे स्वच्छताभियानं सञ्चालितम्। मन्दिराणि परितः सम्पूर्णं क्षेत्रं स्वच्छं विहितुम् एतदभियानम् अतीव प्रेरणास्पदमस्ति। सखायाः अहं सर्वदा कथयामि यत् स्वच्छता नाम एकदिनस्य, सप्ताहस्य वा अभियानं नास्ति, अपि तु अशेष जीवने आचरणीयं कार्यमस्ति। वयमस्मान् परितः तादृशानपि जनान् पश्यामः ये स्वच्छता सम्बद्धेषु विषयेषु आत्मनः सम्पूर्णं जीवनं समर्पितवन्तः। तमिलनाडुराज्यस्य कोयम्बटूर निवासी लोगानाथन वर्यः अपि अतोलनीयः अस्ति।
बाल्ये निर्धनबालानां विदीर्णवस्त्राणि दृष्ट्वा असौ प्रायः दुःखितः भवति स्म। अनन्तरं तेन एतादृशानां बालानां साहाय्यार्थं प्रतिज्ञप्तं स्वस्य चार्जनस्य एकांशं तेभ्यः दातुम् आरब्धम्। यदा धनाभावः आपतितः तदा निर्धनबालानां साहाय्यं कर्तुं लोगानाथनवर्येण शौचालयानां स्वच्छताकार्यमपि सम्पादितम्। विगतेभ्यः 25 वर्षेभ्यः असौ पूर्णसमर्पणेन अस्मिन् कार्ये निरतः अस्ति। साम्प्रतं चामुना 15 शताधिकानां बालानां साहाय्यं विहितमस्ति। अहं पुनः एतादृशानां प्रयासानां प्रशंसां करोमि। देशे सर्वत्र विधीयमानाः एतादृशाः बहवः प्रयासाः न केवलम् अस्मान् प्रेरयन्ति अपितु किमपि नूतनं कर्तुम् इच्छामपि जागरयिष्यन्ति। मम परिवारजनाः 21 शतकस्य बृहत्तमेषु आह्वानेषु जलसुरक्षा अन्यतमा अस्ति। जलस्य संरक्षणं जीवनरक्षणात् न्यूनतरं नैवास्ति। यदा वयं सामूहिकतायाः भावनया किमपि कार्यं कुर्मः तदा साफल्यमपि आप्नुमः। अस्य उदाहरणं देशस्य प्रत्येकं जनपदे स्थाप्यमानाः अमृत सरोवराः सन्ति। अमृत महोत्सव काले भारतेन ये 65,000 अमृत सरोवराः निर्मिताः सन्ति ते आगामिनीनां सन्ततीनां कृते लाभप्रदाः भविष्यन्ति। साम्प्रतम् अस्माकमपि दायित्वमस्ति यत् यत्रापि अमृत सरोवराः निर्मिताः तत्र तेषां सततम् अवधानं करणीयं। ते च जल संरक्षणस्य मुख्य स्रोतोरूपेण वर्तेरन्। सखायाः जल संरक्षणस्य एतासु चर्चासु सतीष्वहं गुजरातस्य अमरेली जनपदे आयोजितस्य जलोत्सवस्य विषये ज्ञातवान्। गुजराते सततवाहिनीनां नदीनामपि अभावः अस्ति, येन जनाः प्रायः वर्षाजलेषु एव निर्भराः भवन्ति। विगतेषु 20-25 वा वर्षेषु सर्वकाराणां सामाजिक संघटनानां च प्रयासैः स्थितिः किञ्चित् परिवर्तिता अस्ति। अनेनैव चात्र जलोत्सवस्य महती भूमिका अस्ति। अमरेली नगरे आयोजितेन जलोत्सवेन जनेषु जलरक्षणस्य सरोवराणां च संरक्षणस्य विषये जागृतिः अभिवर्तिता अस्ति। अस्मिन् जलक्रीडायाः प्रोत्साहनं विहितं। जलरक्षा विशेषज्ञैः सह विचारविमर्शः अपि आयोजितः। कार्यक्रमे सहभागिभ्यः जनेभ्यः त्रिरङ्गवर्णकं जलस्रोतः अतीव रोचते स्म। अस्य जलमहोत्सवस्य आयोजनं सूरतस्य हीरक व्यापारिणः ख्यातनाम्नः सवजीभाई ढोलकिया महोदयस्य संस्थया कृतमासीत्। अहमस्मिन् सम्मिलितं प्रत्येकमपि जनम् अभिनन्दामि। जलसंरक्षणार्थम् एतादृशानामेव कार्याणां सम्पादनार्थं शुभकामनाश्च व्याहरामि। मम परिवारजनाः अद्य अखिलसंसारे कौशलविकासस्य महत्त्वं स्वीकार्यमाणमस्ति। यदा वयं कञ्चित् कौशलं शिक्षयामः तदा न केवलं कौशलं विकासयामः अपितु धनार्जनस्य माध्यममपि प्रापयामः। यदा चाहं ज्ञातवान् यदेका संस्था विगतेभ्यः 4 दशकेभ्यः कौशलविकासे संलग्ना अस्ति तदा अहं ततोपि सन्तुष्टः जातः। संस्थेयम् आन्ध्रप्रदेशस्य श्रीकाकुलं जनपदे अस्ति। तस्याः चाभिधानं बेल्जीपुरम यूथ क्लब अस्ति। कौशल विकासे ध्यानं दत्त्वा बेल्जीपुरम यूथ क्लब इत्यनेन 7,000 महिलाः समर्थाः विहिता वर्तन्ते। एतासु महिलासु अधिसंख्यं तु साम्प्रतं स्वतः एव व्यवसायं कुर्वन्ति। एतया संस्थया बालश्रमं कुर्वतां बालानामपि कृते किञ्चित् कौशलं शिक्षयित्वा तस्मात् दुश्चक्रात् तान् बहिष्कर्तुं साहाय्यम् उपपाद्यते। बेल्जीपुरम यूथ क्लब इत्यस्य वृन्देन FPO इति कृषकोत्पाद संघेन सम्बद्धानां कृषकाणां कृते नूतन कौशलमपि शिक्षितं, येन बहूनां कृषकाणां शक्तिकरणं जातम्। स्वच्छता विषयेपि एतद् युवदलं ग्रामेषु जागृतिं प्रसारयति। एतेन शौचालयानां निर्माणे अपि साहाय्यं कृतमस्ति। अहं कौशल विकासाय अनया संस्थया सम्बद्धेभ्यः सर्वेभ्योऽपि जनेभ्यः प्रभूतं वर्धापनं व्याहरामि। अद्य देशस्य प्रत्येकं ग्रामे कौशल विकासार्थम् एतादृशानां सामूहिक प्रयासानाम् आवश्यकता अस्ति। सखायः यदा लक्ष्यं प्रति सामूहिक प्रयासः भवति तदा सफलताया ऊर्ध्वत्वमपि अधिकतरं जायते। अहं भवद्भिः साकं लद्दाखस्य एकं प्रेरकोदाहरणं संविभाजयितुम् इच्छामि। भवद्भिः पश्मीना इत्यूर्णा वस्त्रस्य विषये अवश्यं श्रुतं भवेत्।
विगतकालतः लद्दाखीयस्य पश्मिना इत्युरुणा वस्त्रस्य बहु चर्चा संजायते। लद्दाखीयं पश्मिना वस्त्रम् अधुना लूम्स ऑफ लद्दाख नाम्ना अखिल विश्वे प्राप्यते। एतत् ज्ञात्वा भवन्तः विस्मिताः भविष्यन्ति यद् एतस्य निर्माणे 15 ग्रामाणां 50,400 महिलाः संलग्नाः सन्ति। पूर्वं ताः स्वीयानाम् उत्पादानां विक्रयं केवलं तत्र आगच्छत् पर्यटकानां कृते एव कुर्वन्ति स्म। परमधुना डिजिटल इंडिया अवधौ ताभिः निर्मिताः उत्पादाः देशस्य विश्वस्य च विभिन्नासु विपणिषु उपलब्धाः भवन्ति। अस्य अर्थः अस्ति यदस्माकं लोकल फॉर वोकल इति स्थानीयं सम्प्रति वैश्विकं भवति। एतेन च आसां महिलानाम् अर्जनमपि वर्धितमस्ति। सखायाः नारी शक्तेः एतादृश्यः साफल्यगाथाः देशस्य प्रत्येकं कोणे वर्तन्ते। एतादृशानां दृष्टान्तानाम् अधिकाधिकं प्रस्तुतीकरणम् आवश्यकमस्ति। अस्य च कृते मन की बात इत्यस्मात् श्रेष्ठतरं माध्यमं किं भविष्यति। अतः भवन्तोऽपि एतादृशानि उदाहरणानि मया साकं यथाधिकं संविभाजयन्तु। अहं च तानि भवतां मध्ये आनेतुं यथाशक्ति प्रयासं करिष्यामि। मम परिवारजनाः, मन की बात प्रसारणे वयम् एतादृशानां सामूहिक प्रयासानां चर्चां कुर्वन्तः आस्मः यैः समाजे बृहत् परिवर्तनानि समागतानि। मन की बात कार्यक्रमस्य विशिष्टा उपलब्धिः अस्ति यदनेन रेडियो जातं प्रत्येकं गृहे बहु लोकप्रियं विहितमस्ति। माई गोव माध्यमेन अहम् उत्तरप्रदेशस्य अमरोहातः रामसिंह बौद्धस्य पत्रं प्राप्तवान्। रामसिंहः विगतेभ्यः कतिपयेभ्यः दशकेभ्यः रेडियो संग्रहकार्ये निरतः अस्ति। असौ निगदति यत् मन की बात कारणेन तस्य रेडियो संग्रहालयस्य विषये जनानां जिज्ञासा बहुवर्धिता अस्ति। तथैव मन की बात कार्यक्रमेण प्रेरितेन अहमदाबादस्य तीर्थधाम प्रेरणा तीर्थेन एका रुचिकरी प्रदर्शनी आयोजिता अस्ति। अत्र भारतस्य विदेशानां च शताधिकानि पुरातनानि रेडियो यन्त्राणि प्रदर्शितानि सन्ति। अत्र मन की बात कार्यक्रमस्य अद्यावधिकानि सर्वाण्यपि प्रकरणानि श्रोतुं शक्यन्ते। कतिपये अन्येपि दृष्टान्ताः सन्ति यैः ज्ञायते यत् कथं जनाः मन की बात प्रसारणेन प्रेरिताः सन्तः आत्मनः व्यवसायम् आरब्धवन्तः। एतादृशमेव उदाहरणं कर्णाटकस्य चामराजनगरस्य वर्षायाः अस्ति, या हि मन की बात माध्यमेन आत्मनिर्भरं भवितुम् उत्प्रेरिता। अस्य कार्यस्य एकेन प्रकरणेन प्रेरिता असौ कदलीतः जैविकोर्वरकस्य निर्माणम् आरब्धवती। प्रकृत्यै समर्पितायाः वर्षा भगिन्याः उपक्रमः अन्येषामपि कृते अर्जनावसरान् आनीतवान् अस्ति। मम परिवारजनाः, श्वः नवंबर मासस्य 27तमे दिनाङ्के कार्तिकपूर्णिमा पर्व अस्ति। अस्मिन् दिने देवदीपावली अपि आचर्यते। मम मनः संकल्पयति यदहं काश्याः देवदीपावलिम् अवश्यं साक्षात् कुर्याम्। परमस्मिन् समये अहं काशीं गन्तुं न पारयामि, किन्तु मन की बात माध्यमेन बनारस जनेभ्यः शुभकामनाः अवश्यमेव प्रेषयामि। अस्मिन् समयेपि काशी घट्टेषु लक्षाधिकाः दीपाः प्रज्वलिताः भविष्यन्ति। भव्यम् आरती गायनं भविष्यति। लेजर प्रदर्शनं भविष्यति। भारतात् विदेशेभ्यश्च लक्षशः जनाः देवदीपावल्याः आनन्दं लप्स्यन्ते। सखायाः, श्वः पूर्णिमावसरे गुरुनानकदेवस्य प्रकाश पर्व अपि अस्ति। गुरुनानकदेवस्य बहुमूल्याः सन्देशाः अद्यत्वेपि न केवलं भारतस्य अपि तु समग्र विश्वस्य कृते प्रेरणास्पदाः प्रासङ्गिकाश्च वर्तन्ते। ते अस्मान् सरलतायाः, सद्भावस्य, अन्यान् च प्रति समर्पणस्य कृते प्रेरयन्ति। गुरुनानकदेवेन सेवाभावस्य, सेवाकार्याणां च यः उपदेशः कृतः तस्य परिपालनम् अस्माकं सिक्ख भगिनी भ्रातरः सम्पूर्णे विश्वे कुर्वन्तः दृश्यन्ते। मन की बात श्रोतृभ्यः गुरुनानकदेवस्य प्रकाश पर्वणः हार्दिक्यः शुभकामनाः विलसन्तु तराम्। मम परिवारजनाः, मन की बात इत्यत्र साम्प्रतम् एतावदेव। शीघ्रमेव 23+200तमं वर्षं समाप्तिं प्रति प्रयाति। यथा पूर्वम् अस्मिन् समयेपि अहं च भवन्तश्च चिन्तयामः यत् अरे इदमपि वर्षम् एतावत् शीघ्रं गतं। परम् एतदपि सत्यमस्ति यद् एषः वत्सरः भारतस्य कृते असीमोपलब्धीनां समयः अवर्तत। भारतस्य च उपलब्धयः प्रत्येकं भारतीयस्य उपलब्धयः सन्ति।
अहम प्रसन्नः अस्मि यत् मन की बात प्रसारणं भारतीयानाम् एतादृशीनाम् उपलब्धीनां प्रकाशनार्थं शक्तियुतं माध्यमं सञ्जातम्। अग्रिमे समये देशवासिनां प्रभूतानां सफलतानां विषये भवद्भिः सह पुनः चर्चा भविष्यति। तावत् पर्यन्तं सौप्रस्थानिकं व्याहरन्तु। कोटिशो धन्यवादाः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।